नमोस्तु सकलेभ्यः संस्कृतानुरागिभ्यः दर्शकेभ्यः। अद्य अस्मत्समक्षं राजते कश्चन विशिष्टः संस्कृतानुरागी, यः सम्भाषणसन्देश नाम पत्रिकायाः सह सम्पादकः अस्ति। अथ असौ भारतीयज्ञानपरम्परायाः अपि विशिष्टः कश्चन प्रसारकः। तावत् अहं डॉक्टर सचिन कठाले वर्यस्य स्वागतं करोमि वार्तावल्याः साक्षात्कारक्रमे। महोदय, मम प्रथमः प्रश्नः यत् भवान् बोटनी इन् अथर्ववेद अथ MSc इति तावत् तत्र PhD अपि भवान् कृतवान्, अथ MSc इति उपाधिः अपि भवता गृहीतः अस्ति। कथमिव संस्कृतेन सह सम्बन्धः जातः भवतः? उत्तमः प्रश्नः। वस्तुतः अहं तु वनस्पतिशास्त्रस्य बोटनी इत्यस्यैव छात्रः। तस्मिन् काले पैशन इति यः शब्दः उच्यते तथा वनस्पतिशास्त्रं मम अत्यन्तं प्रियः विषयः आसीत्। स इदानीमपि अस्ति, किन्तु यदा अहं BSc अन्तिमवर्षे पठन् आसम् तदा कस्यचित् संस्कृतवर्गस्य सूचना लब्धा। तत्र मया गतं मित्रैः सह सम्भाषणं पाठयितुं कश्चन वर्गः सः आसीत्। तस्मिन् वर्गे यदा अहं भागं गृहीतवान् तदा सम्भाषणस्य आरम्भः जातः। सा मम कृते नूतना काचित् भाषा या भासमाना आसीत्, तस्यां लघु वक्तुं शक्यते प्रगतिः काचित् अभवत्। तदा कस्मिंश्चित् कार्यक्रमे आयोजकैः अहं सूचितः यत् भवान् तु वनस्पतिशास्त्रस्य छात्रः अस्ति, अतः भारतीयवनस्पतिशास्त्रं मनसि निधाय भवान् किमपि प्रस्तौतु। अस्तु। तद् श्रुतवतः मम तु लघु हृदयाघातः जातः। यतोहि पाठ्यक्रमादिषु यद्यद्वा पठितं तत्र भारतीयता कुत्रापि न आसीत्। उदाहरणम् एकं तत्रत्यः विषयः आसीत् वर्गीकरणं, क्लासिफिकेशन् आफ् प्लांट्स्। तत्तु BSc MSc इत्यादि कक्षासु यत् पठितमासीत् कस्यचित् वैदेशिकस्य नाम एव आसीत्, किन्तु आश्चर्यस्य समुद्रः नाम ऋग्वेदे यः विश्वस्य प्रप्रथमः ग्रन्थः इति उच्यते, ऋग्वेदे वनस्पतीनां वर्गीकरणम् अस्ति, अथर्ववेदे अस्ति, पुराणेषु अस्ति, किन्तु कस्मिंश्चिदपि पाठ्यक्रमे तद् न पाठितम्। अतः महान्तं खेदम् अनुभूतवान्। संस्कृतविषये यः महान् आदरः आसीत्, सः आदरः सहजतया संस्कृतं प्रति गतः इति अहं वक्तुं शक्नोमि। स्मरामि, अहं तत् परिवर्तनं स्मरामि। इदानीं 2520 अहं संस्कृतभारत्याः पूर्णकालिककार्यकर्तृरूपेण कार्यम् आरब्धवान्। तदनन्तरम् इदानीं प्रायः 8 वर्षाणि जातानि स्युः, अहं मम शोधकार्यं पूर्णं कृतवान्, तदपि ज्येष्ठानां मार्गदर्शनेन। विषयः तु आसीत् यथा भवता पूर्वमेव उल्लिखितम्, अथर्ववेदे वनस्पतिविज्ञानं। सत्यं। स च विषयः विशिष्टः एतदर्थमस्ति, डिपार्ट्मेंट ऑफ बॉटनी मध्ये वनस्पतिशास्त्रविभागे किन्तु संस्कृतलिप्या संस्कृतभाषया लिखितः सः मम ज्ञानानुगुणं भारतस्य प्रप्रथमः प्रबन्धः। स्वाभाविकतया विश्वस्यापि प्रथमः प्रबन्धः स्यात्। तत्रत्या भाषा कीदृशी इति भगवान् जानीयात्, किन्तु संस्कृतेन लिखितः वनस्पतिशास्त्रसम्बद्धः सः प्रथमः प्रबन्धः इति आसीत्। कुतश्चित् प्रकाशितः अपि तत्र एषः प्रकाशितः न जातः। प्रकाशनस्य विषये मया नैर्भर्यं न दर्शितं। कदाचित् अग्रे पश्येम, यतोहि कार्यस्य बाहुल्यमस्ति। किन्तु तदा यः BSc अन्तिमवर्षतः यः संस्कृतप्रवासः आरब्धः, सः एव प्रवासः इदानीमपि अनुवर्तते। गच्छता कालेन सङ्घटने विभिन्नानि दायित्वानि निर्वहन् यदा सम्भाषणसन्देशस्य सहसम्पादकरूपेण नियुक्तः तदा एव पत्रिकया सह मम सम्बन्धः जातः। ततः पूर्वम् अहं केवलं ग्राहकः प्रचारकः आसम्। एवं महोदय, एषु दिवसेषु तत्र भारतीयज्ञानपरम्परायाः तत्र सर्वत्र प्रसारः तत्र दरीदृश्यते। अहं ज्ञातुकामः यत् भवता शोधः कृतः एतस्मिन् विषये, वनस्पतिशास्त्रं तत्र कथमिव लभ्यमानं भवति अथर्ववेदे इति। तर्हि नाम एतस्य शोधकर्मणः तत्र किमपि औचित्यं, विशेषौचित्यं भवान् तत्र प्रदर्शयति? नाम बहुत्र इदानीं तु अवसरः एव अस्ति। निश्चयेन अहं यदा यदा अवसरः लब्धः तदा तदा तान् विषयान् तत्र वदामि अवश्यं। यथा मया
क्लासिफिकेशन् इति विषये उक्तं सः एक एव विषयः महात् आश्चर्यं जनयति। तदतिरिच्य अपि प्रत्यक्षं बॉटनी इति न स्यात्, किन्तु अथर्ववेदे मया उपशतानां वनस्पतीनां नामानि प्राप्तानि। तच्च बहूनि सूक्तानि वनस्पतिनाम्ना एव सन्ति। तावद् महत्त्वं तस्मिन् काले वनस्पतिशास्त्रस्य आसीत् इति वयं तदा ग्रहीतुं शक्नुमः। तदतिरिच्य शोभायाः वर्धनार्थं वनस्पतीनाम् उपयोगः, रोगनिवारणार्थं वनस्पति उपयोगः, शत्रुभ्यः रक्षणार्थं वनस्पति उपयोगः इत्यादयः विषयाः तत्र सन्ति। तत्र सूक्ष्मं संशोधनं न कृतं, किन्तु कर्तुं शक्यते। अनन्तरं विभिन्नाः प्रकाराः वनस्पतीनां तेपि तत्र दत्ताः, नाम क्लासिफिकेशन् भिन्नं, तदतिरिच्य अपि विभिन्नाः प्रकाराः दत्ताः सन्ति। ग्राफ्टिंग, एकस्य सस्यस्य अपरसस्येन योजनेन यत् तृतीयसस्यं लभ्यते तादृशः विषयः अपि तत्र दत्तः सन्ति। ग्राफ्टिंग इति शब्दः न स्यात्, प्रक्रिया तु अस्ति। अतः तादृशान् अंशान् यत्र यत्र शक्यं तत्र तत्र अवश्यं वदामि। जनानां तत्र आश्चर्यं भवति, श्रद्धा अपि वर्धते। सत्यं। तत्र सम्भाषणसन्देशपत्रिकायाः तत्र सह सम्पादकत्वमपि भवान् बिभर्ति। अहं ज्ञातुकामः यत् एतस्य नाम सम्भाषणपत्रिकायाः तत्र एतस्याः पत्रिकायाः किमस्ति ऐतिह्यम् अथ पत्रपत्रिकानां विशेषतः संस्कृतपत्रपत्रिकाणां तत्र ऐतिह्यविषये भवान् संक्षिप्य यदि वदेत् अथ सम्भाषणपत्रिकायाः वैशिष्ट्यमपि तत्र। 80-81 इति चिन्तयतु। 1981तमे वर्षे संस्कृतस्य आन्दोलनम् आरब्धम्। वस्तुतः तस्य आन्दोलनस्य मूलं पत्रिकायाः चिन्तनम् आसीत् इति इतिहासरचयितारः ज्येष्ठाः वदन्ति। काचित् पत्रिका करणीया, यस्याः पत्रिकायाः आधारेण समाजे सर्वत्रापि संस्कृतं गच्छेत् इति। किन्तु पठितारः के इति प्रश्नः आसीत्। यतोहि सामान्यः जनाः संस्कृतं न जानाति स्म। विद्वांसः ये जानन्ति तेषां भाषाम् अन्ये अवगन्तुं न शक्नुवन्ति स्म कठिनत्वात्। अतः सरलेन संस्कृतेन काचित् पत्रिका करणीया इति चिन्तितम् आसीत्। किन्तु तदानीन्तनकाले आदौ भाषायाः प्रचारः भवतु, पठितॄणां निर्माणं भवतु, अनन्तरं पत्रिकायाः आरम्भः भवतु इति ज्येष्ठाः समाजचिन्तकाः सूचितवन्तः। अतः प्रायः 13 वर्षाणि चिन्तनस्य आरम्भानन्तरं पत्रिकया स्वीकृता। 81तमे सामान्यतया वर्षे चिन्तनस्य आरम्भः जातः स्यात्। सेप्टेम्बर् मासे 94तमे वर्षे पत्रिकायाः आरम्भः जातः। तन्नाम गतमासद्वयात् पूर्वम् एषा पत्रिका 30 वर्षीया जाता अस्ति। अतः सरलेन संस्कृतेन गृहस्य अथवा समाजस्य सर्ववयोमतां जनानां पठनयोग्यता यथा स्यात् तथा पत्रिका एषा तदा आरब्धा। इदानीमपि अत्यन्तम् आनन्देन सन्तोषेण च वक्तुं शक्नुमः, गतेषु 30 वर्षेषु एकमपि अपवादं विना निरन्तरं प्रतिमासम् एषा पत्रिका प्रकाशिता अस्ति, प्रकाश्यमाना अस्ति। अपूर्णा अङ्कः अथवा संयुक्ताङ्कः अपि एतस्याः पत्रिकायाः कदापि न आसीत्। समग्र अङ्कः सर्वदापि प्रकाशितः इति स्वाभिमानम् उद्घोषयितुम् इच्छामः। महोदय, वस्तुतः सम्भाषणपत्रिकायां तत्र बहवः विषयाः तत्र नाम गृहीताः भवन्ति। नाम वार्तादिकं वा भवेत् अथवा तत्र उपन्यासादिकं, लेखादिकं, बन्धादिकं वा। अहं ज्ञातुकामः यत् वस्तुतः भारतीयज्ञानपरम्परायाः अपि तत्र विषयाः तत्र अन्तर्मुखिनः भवन्ति वा तत्र, यतोहि भवादृशः तत्र सह सम्पादकः अपि मादृशः इति कारणेन केवलं न, किन्तु बहवः सन्ति लेखकगणे विद्यमानाः ये विभिन्न विषयान् आश्रित्य लेखान् लिखन्ति। उदाहरणार्थं ज्योतिषमस्ति, मन्दिररचना अस्ति, भूगोलमस्ति, गणितमस्ति, वनस्पतिशास्त्रविषये तु यत्र यत्र शक्यम् अहम् अपि लिखामि, अन्येपि लिखन्ति। जीवशास्त्रम् इति अस्ति, जेनेटिक्स् इति विषयस्य केचन अंशाः तत्र स्वीकृताः सन्ति। भारतीयवैद्यकीयशास्त्रमस्ति, अथवा जीवनावश्यकविज्ञानम् इति यद् वदन्ति, लैफ् सैन्स्, तद्विषये मम ज्ञानानुसारं मध्ये अस्माभिः किञ्चन सङ्कलनमपि कृतं। पाषाणस्य उपयोगेन दुग्धतः दधिनिर्माणम् इति आधुनिकविषयोपि आधुनिक नाम इदानीम् इदमिदानीं प्रसिद्धिं गतः विषयः तत्र अस्ति।
पुनः विभिन्नाः आकाशगङ्गाः कथं सन्ति, तेषां रचना कथं भवति इत्यादि विषयाः अपि तत्र स्वीकृताः सन्ति। बहवः लेखाः तदा तदा प्रकाश्यन्ते सन्ति। बहुशः धन्यवादाः महोदय, अत्र भवन्तं तत्र धन्यवादान् विज्ञापयामि। नमो नमः।